नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुभङ्गौडपदं महान्तं गोविन्दयोगीन्द्रमथाशिष्यं श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्नावलकं च शिष्यं तन्तोटकं वार्तिककारमन्यान् अस्मद्गुरून् सन्ततमानतोऽस्मि स्मृतिपुराणानाम् आलयं गुरुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं सूत्रभाष्यकृतो वन्दे भगवन्तो पुनः पुनः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः येषाञ्जन्मसान्निध्यात् भयमुक्तो ब्रह्माम्यहं ज्ञानाप्तयेतुदान् वन्दे यज्ञेशान् गुरुनायकान् नमः श्रीशङ्करानन्द गुरुपादाम्बुजन्मने सविलासमहामोहग्राहग्रासैकगर्भणे सविकल्पस्य लक्ष्यत्वे लक्ष्यस्य स्यात् अवस्तुता निर्विकल्पस्य लक्ष्यत्वं न च दृष्टन्न संभवी। किमुक्तमस्ति एतावता किम् उक्तमित्युक्तौ ब्रह्म यद्वर्तते तत्त्वमसि इत्यत्र यद्ब्रह्म स च केवलं लक्ष्यार्थः इति उक्तं। लक्ष्यार्थः अस्ति स तु वाच्यार्थः नास्ति इत्यादिकम् उक्तं। वाच्यार्थः लक्ष्यार्थमध्ये लक्ष्यार्थः इति अस्ति इति उक्तम्। अत एव तैः मायाविद्यविवाहे एव उपादित्य परजीवो इत्यादिकं सर्वम् उक्तम्। इदानीं किम् उच्यते तैः परं ब्रह्मैव लक्ष्यते इति तु सम्यक्, किन्तु इदानीं किम् उच्यते इदानीं तत्र अयं जो यः विकल्पः वर्तते सविकल्पस्य लक्ष्यत्वे लक्ष्यस्य स्यात् अवस्तुता इति यो श्लोकः वर्तते स श्लोकः वस्तुतस्तु पूर्वपक्षपरः अस्ति। नाम द्वैतीनां परः अस्ति। अतः एव तैः उक्तं सविकल्पस्य लक्ष्यत्वे लक्ष्यस्य स्यात् अवस्तुता। तत्र किमुक्तं किं महावाक्येन लक्ष्यं सविकल्प उत विकल्पे प्रथमपक्षे दोषम् आह पूर्ववादी इति उच्यते। नाम किम् इत्युक्तौ महावाक्येन किम् उच्यते लक्ष्यम् उच्यते इति उक्तं। तत्र पुनः एवम् अयं किं क्रियते अस्माभिः तत्र विकल्पः क्रियते। नाम एतत् सविकल्पं ब्रह्म लक्ष्यते वा उत निर्विकल्पं ब्रह्म उच्यते। सविकल्पं वा ब्रह्म निर्विकल्पं वा इति प्रथमतः प्रश्नः क्रियते। तदेव उक्तं यदि सविकल्पम् अस्ति नाम निर्विकल्पम् अस्ति इति उक्तव्यं। प्रथमतः द्वितीयः पक्षः कृतव्यः। सविकल्पस्य नाम किम् उक्तम् इति सविकल्पस्य इत्यस्य को अर्थः इत्युक्तौ सविकल्पस्य नाम विकल्पेन विपरीतत्वेन कल्पितेन नामजात्यादिना रूपेण स वर्तते सविकल्पं। नाम किं यः विकल्पः स विकल्पः विकल्प इत्यस्य को अर्थः इत्युक्तौ नामजात्यादिरूपः अर्थः। नाम अस्ति तस्य जातिः अपि अस्ति इत्यादि यद् वर्तते। नाम अयं ब्राह्मणः अस्ति अयं जातिजातः। तदनन्तरं तस्य डित्थोऽयं श्यामोऽयम् इति यद् वर्तते स च नामरूपः। अथवा यदा प्रणवः किमपि वदतु इदं नामरूपः। नाम जाति गुण संबंध क्रियादिषु एवमस्ति। तदनन्तरं गुणः भवति गुण नाम जात्यादि इत्यनेन इदं सर्वं वक्तव्यमस्ति। नाम जात्यादिना किमस्ति प्रथमतः नाम इत्युक्तौ मया उक्तम् अयं प्रणवः अयम् इत्यादिकम् उक्तं। तदनन्तरं जाति इत्यनेन अयं ब्राह्मणः अयं शूद्रः वा इत्यादिकम् उक्तं। तदनन्तरं भवति गुणः नाम सा किं करोति वा इति। यथा अयम् एकः एवं भवति अयम् अध्यापकः अस्ति इदं पण्डितः अस्ति पिता एवं सर्वमस्ति तत् स च गुणः। तदनन्तरं क्रिया अथवा गुणः इत्यस्य एव वक्तव्यं श्यामः अस्ति श्यामोऽयं नाम अयं कृष्णवर्णः अथवा पीतवर्णः वा इत्यादि किमपि। अथवा एवं पाचकः इत्यनेन क्रिया उच्यते। सा पाकं करोति इति पाचकः अध्यापनं करोति इति अध्यापकः इत्यादिरीत्या नामरूपजात्यादिना सह वर्तते इति सविकल्पः इति उक्तं।
एवं निर्विकल्पस्य को अर्थः एतद् नामजात्यादिरूपं यस्य नास्ति सः भवति निर्विकल्पः। गृहीतं? तर्हि किमुक्तं सविकल्पस्य विकल्पेन विपरीतत्वेन कल्पितेन नाम विकल्पेन इत्यस्य अर्थः विपरीतत्वेन तस्यैव अर्थः कल्पितेन तस्य अर्थः किम् इत्युक्तौ नामजात्यादिना कल्पितनामजात्यादिना इत्यर्थः। नाम सर्वं यत् कल्पितमस्ति तत् सर्वं तत्र वस्तुतस्तु नास्ति, किन्तु अस्माभिः किमपि कल्प्यते इत्युक्तौ कल्पना अस्ति केवलं तदा अतः उक्तम्। अतः यत् भवति सविकल्पः लक्ष्यस्य अवस्तुता। तर्हि तत् स्यात् तर्हि किमुच्यते? तर्हि लक्ष्यस्य अवस्तुता स्यात्। यदि एवं सविकल्पः अयं यदि किं लक्ष्यार्थः यदि ब्रह्म अस्ति किन्तु ब्रह्म कीदृशं तर्हि सः सविकल्पं ब्रह्म इति यदि उच्यते चेत् तर्हि किमुच्यते? अवस्तुता स्यात् नाम तस्य मिथ्यात्वं स्यात्। मिथ्यात्वं न केवलं मिथ्या इति न वक्तव्यं, मिथ्यात्वं वक्तव्यं। कुतः इत्युक्तौ तत्र नामजात्यादिषु यदि वर्तते चेत् तर्हि सः वाक्यार्थः एवं वाक्यार्थः नाम इत्युक्तौ नामजात्य इत्यादिकं सर्वं कल्पितमेव अस्ति। कल्पितवस्तुना यदि सा कल्पितवस्तु अस्ति इति चेत् उच्यते चेत् तर्हि सर्वं वस्तु मिथ्या भवति। एवमस्ति, यद्यत् कल्पितं तत्तत् मिथ्या इति सर्वत्र अस्ति यत् कल्पितम्। अत एव एवम् उक्तं तैः नामजात्यादिना एवं तस्य लक्ष्यत्वे वाक्येन बोध्यत्वे नाम तस्य लक्ष्यत्वे नाम यदि सः यदि वाक्येन बोध्यते नाम अस्य तत्त्वमसि इति इत्यत्र महावाक्यं वर्तते। तेन महावाक्येन यदि तस्य बोधः भवति कस्य? सविकल्पब्रह्मबोधः भवति। गृहीतं? सविकल्पब्रह्मबोधः भवति इति उच्यते चेत् तर्हि किं लक्ष्यस्य वाक्यार्थतया लक्ष्यस्य अवस्तुता स्यात्, मिथ्यात्वं स्यात्। यदि सः बोधः महावाक्यस्य बोधः यदि एवं स्यात् सविकल्पब्रह्म इति अर्थः स्यात् तर्हि किं भवेत्? तत्र सर्वत्र ब्रह्म इत्यस्य सर्वमपि कल्पितत्वात् सर्वं मिथ्या भवेत्। कल्पितत्वात् यत्किमपि भवतु यत्किमपि अस्ति किमस्ति ब्रह्म यद् वर्तते किल किमपि भवतु तत्र एकमपि धर्मः नास्ति, एकोपि धर्मः नास्ति, एकमपि न एकोपि धर्मः नास्ति यत्किमपि भवतु। अत एव सः किमुच्यते? स्वगतभेदशून्यत्वं सजातीयभेदशून्यत्वं विजातीयभेदशून्यत्वम् इत्यादिकम् उच्यते। तत्र किं सजातीयभेदशून्यत्वम् इत्यस्य को अर्थः? यदि एकं अस्ति सजातीय नाम अस्माकं जातिः अस्ति किल तादृशजातेन यदा वयं सर्वे अपि जातयः भवामः तर्हि एकावती तस्य अत्र च मम भेदः वर्तते। अतः किं वक्तव्यं? सजातीयभेदः अत्र अस्ति तत्र नास्ति इत्यादिकम् उक्तव्यं। तत्तु तद् भेदः अथवा एवं वक्तव्यं यदि एकः वृक्षः वर्तते यदि सर्वेपि समानाः वृक्षाः सन्ति नाम सर्वेपि आम्रवृक्षाः सन्ति आम्रवृक्षाः सन्ति इत्यस्य को अर्थः? सर्वेपि एकजातीयाः एव एते आम्रजातीयाः एव एते वृक्षाः इत्यर्थः। तर्हि तत्र किं भवति? तत्र एकं नाम तर्हि तत्र सर्वत्र एवं शत एवं वक्तव्यं शतवृक्षाः सन्ति तत्र सर्वत्र आम्रजातीयाः एव वृक्षाः सन्ति तर्हि किं वक्तव्यम्? इदं सर्वम् एकमेव अस्ति एवं कर्तव्यं। तर्हि तस्य को अर्थः? तर्हि अत्र स्वजातीयभेदशून्यत्वं तत्र वर्तते इति वक्तव्यं। तादृशरीत्या यदि वयं वदामः भेदशून्यत्वं नाम तस्य एव अर्थः सजातीयभेदशून्यं नाम विजातीयभेदशून्यत्वं प्रथमतः इति विजातीय नाम तत्र किमस्ति? यदि एवमस्ति शतवृक्षाः सन्ति आम्रवृक्षस्य एवञ्च एकः चिञ्चवृक्षः वर्तते स च एकः एव अस्ति तर्हि तत्र किं वक्तव्यम्? अत्र एवं च भेदः तत्र अयम् अस्मात् भिन्नः इत्यादि प्रतीतिः भवत्येव। तर्हि
सः भेदः यद् वर्तते स च अत्र आम्रवृक्षे च भेदः वर्तते स भेदः कीदृशः एवञ्च विजातीयभेदः इति वर्तते विजातीयभेदः तच्च यदि शतेषु वृक्षेषु यदि समानं पश्यामश्चेत् तर्हि तत्र नास्ति किन्तु तत्र अस्ति तर्हि एवं रीत्या उच्यते तत्र उच्यते सजातीयभेदः विजातीयभेदः इत्यादिकम् उच्यते तदनन्तरं स्वगतभेदः इति उच्यते भेदः स्वगतभेदः नाम तत्र तस्यैव शाखा पुष्प एकमेव किमपि एकं वृक्षमेव स्वीकरोतु शाखा अस्ति स्वगत नाम स्व अवयव भेदशून्यत्वम् इत्यर्थः एवं शाखा अस्ति पुष्प अस्ति एतयोः परस्पर भेदः अस्ति कि न अस्ति भेदः अस्ति नास्ति इति वक्तुं न शक्यते तर्हि सः भेदः अस्ति स्वगतभेदः किन्तु ब्रह्मणि सजातीयभेदोपि नास्ति नाम तस्य कोऽपि ब्रह्मणः यत् कोऽपि सजातीय नास्ति सजातीयमेव किमपि नास्ति तर्हि सः भवति ब्रह्म तर्हि तत् किं वक्तव्यं सजातीयभेदशून्यत्वं तत्र आगतं विजातीयमपि तस्य विजातीयमेव कोऽपि नास्ति इत्युक्तं विजातीयभेदशून्यत्वमपि तत्र आगतमस्ति एवं स्वगतभेदशून्यत्वं नाम तस्य सर्वम् अखण्डमेव अस्ति इति कृत्वा तस्य विकल्पः एव नास्ति अतः तत् अखण्डम् इति वक्तव्यं तस्य किं तर्हि एतत् सर्वं स्वजातीयविजातीयभेदशून्यत्वम् इत्यादिकं भवता उच्यते किन्तु तत्र यदि नामजात्यादिना यदि वर्तते चेत् तर्हि सर्वमपि एव वक्तव्यं सर्वं कल्पितम् अस्ति तदेव अस्ति अस्माभिः किं क्रियते पश्यतु एवं वक्तव्यं गणपतेः अर्चना अस्माभिः क्रियते तद् गणपतेः अर्चना यत् क्रियते स किं नाम तत्र यत् गणपतिः इति यत् नाम अस्ति तच्च वास्तविकं नाम वा इत्यस्य नाम वास्तविकमस्ति वा नैव नास्ति इति कुतः वक्तव्यं तो नास्ति अयमस्ति इति उक्त्वा अयं नास्ति इति वदति वा यतः हि तत्र गणपति वा दुर्गा वा अथवा विष्णु वा यत्किमपि भवतु तत्र सर्वत्र नाम इदं सर्वं मायोपाधिकरीत्या उच्यते किमस्ति उपाधि वर्तते अतः उपाधि वर्तते इत्युक्त्वा उपाधि नाम कः अर्थः तर्हि सः अन्यधर्मस्य आश्रयः अस्ति तत् एव वक्तव्यं नाम माया अस्ति तदानीमेव तस्य नाम भवति गणपति इति यदि माया इति एतत् कर्तव्यं किं ततः निष्कासनीयं नाम यत्किमपि नास्ति तर्हि किं वक्तव्यं तस्य नाम किं वक्तव्यं किमपि नास्ति तस्य नाम एव नास्ति वस्तुतस्तु तर्हि तस्य रूपं वा गुणो वा यत् किमपि भवतु तत्सर्वमपि वस्तुतस्तु सर्वम् इदं किम् उच्यते सर्वे एतत् मिथ्या एव कल्पितत्वमेव अस्ति एवं सर्वम् उपाधिगतमेव अस्ति अन्यत् किमपि नास्ति एवमेव वक्तव्यम् अन्यथा नैव भवति अयं यत् अस्माभिः किम् उच्यते अयं परमेश्वरः अस्ति परमेश्वरोपि वस्तुतस्तु यदि सम्यक्तया पश्यामः सम्यक्तया तर्हि सोपि परमेश्वरः अपि यदा माया आश्रयः भवति तदानीमेव सः परमेश्वरः मायाया यदि आश्रयः नास्ति चेत् तर्हि सः परमेश्वरोपि नास्ति इति अस्ति एतत् बहु कठिनं वस्तुतस्तु किन्तु इदमेव सत्यं किम् अत एव गणपतिः इति उच्यते सोऽपि मिथ्या वस्तुतस्तु यदि वक्तव्यं चेत् तर्हि एतद् वक्तव्यं दुर्गा इति अस्ति सोऽपि मिथ्या मिथ्या नाम किं मिथ्या नाम नास्ति इति न वक्तव्यं तत्र किमस्ति एवमेव भासते इत्येव वक्तव्यं यतोहि सः मिथ्या यद् वर्तते किल मिथ्याशब्दस्य अयमर्थः अस्ति एतत् किं वक्तव्यं यत् सत्यमपि नास्ति आणि असत्यमपि नास्ति एतद् उभयोः अपि मिलित्वा यत् किमपि रूपं भवति यत् किमपि भवतु तस्यैव अनिर्वचनीयत्वम् इति उच्यते तदेव मिथ्या इति उच्यते
तसे अन्य विकल्पा भवन्तु तथापि तर्हि अस्य को अर्थः इत्युक्तौ विकल्पो सविकल्पस्य लक्ष्यते मया इदं किम् उक्तम् इति यदि सविकल्पं लक्ष्यमस्ति अस्माकं तर्हि किं वक्तव्यं तर्हि सविकल्पं नाम तत्र नाम एवम् आगतं नाम तदेव मिथ्या तर्हि तत्र जाति अपि मिथ्या तदपि मिथ्या एव वक्तव्यम् एवं सर्वं मिथ्या अस्ति तर्हि तस्य विकल्पस्य स्यात् अवस्तुता तर्हि किं वक्तव्यम् इदम् अवस्तु नास्ति इदं च अवस्तुता अस्ति इत्युक्ते मिथ्या अस्ति इति वक्तव्यम् इति अर्थः उच्यते यदि निर्विकल्पं स्यात् लक्ष्यत्वं तर्हि इदानीं किम् अयमेव विकल्पः भवति स निर्विकल्पः एव ब्रह्मविषयो भवतु नाम निर्विकल्पं ब्रह्म अस्माभिः उच्यते तत्त्वमसि इत्यत्र तत्पदेन एवञ्च त्वं पदेन उभयत्रापि निर्विकल्पस्यैव बोधः भवति नाम निर्विकल्पस्य ब्रह्मबोधः इत्युक्तौ यत्किमपि नास्ति विकल्पेन शून्यम् इत्यर्थः निर्विकल्पं नाम किं विकल्पेन शून्यं विकल्पो नाम मया यदुक्तं नामजात्यादिकं तत्सर्वं शून्यं नामपि नास्ति जात्यादि नास्ति इत्यादिकं वक्तव्यं तं सर्वमपि शून्यम् इति उच्यते चेत् तर्हि तत्र उच्यते निर्विकल्पस्य लक्ष्यत्वं यदि तथा उच्यते चेत् तर्हि उच्यते न च दृष्टं न च सम्भवी इदं कस्यापि लोके एतदपि न किमपि दृष्टमस्ति नाम कस्यापि अस्माकम् उदाहरणं न वयं पश्यामः यत्किमपि पश्यामश्चेत् तर्हि सर्वत्र सविकल्पस्यैव पश्यामः अन्यत्र निर्विकल्पस्य कदापि न पश्यामः एवञ्च एतत् नास्ति अपि एवञ्च न सम्भवी अपि नाम तत् कदाचित् उत्पन्नम् अपि न भवति सम्भवति इत्युक्तौ एवमेव अर्थः कर्तव्यः न उपपद्यमानमपि न भवति तर्हि तत्र किम् उक्तं निर्विकल्पस्य लक्ष्यत्वं न दृष्टं न च सम्भवी इदमुभयमपि उक्तं नाम इदम् अस्माभिः कदापि न उक्तमस्ति कदापि न दुःखं नाम निर्विकल्पं यद् ब्रह्म अस्ति तद् निर्विकल्पस्य एवम् अस्माकं यत्किमपि उदाहरणमस्ति एतद् नास्ति उदाहरणं वयं किमपि न दृष्टम् अस्माभिः न शक्यते तदनन्तरम् एतत् उपपद्यमानमपि नास्ति नाम युक्त्यापि तत् न भवति उदाहरणेनापि न तद् भवति इत्यर्थः युक्त्यापि न भवति उदाहरणेन तद् न भवति इत्यर्थः अतः दृष्टं न च सम्भवी इति उक्त्वा एतत्पर्यन्तं किम् उक्तम् इत्युक्तौ एतत् सर्वं पर्यन्तं पूर्वपक्षः उक्तः अस्ति पूर्वपक्षः नाम का अर्थः पूर्वपक्षः नाम तत् सर्वे द्वैतिनः आगताः वस्तुतः तु एका एव न वस्तुतः तु सर्वे द्वैतिनः तथापि यदि अत्र यदि प्रथमं वक्तव्यं चेत् तर्हि नैयायिकाः एव आगताः सन्ति एवमस्ति सविकल्पस्य निरक्ष्यत्वं न च दृष्टं न च सम्भवी अतः इदानीम् एतैः उच्यते कैः सिद्धान्तिभिः उच्यते विकल्पो निर्विकल्पस्य सविकल्पस्य वा भवेत् आद्ये व्याहतिरन्यत्र अनवस्थात्माश्रयादयः इति उक्तमस्ति तैः किम् उक्तम् इत्युक्तौ तैः किम् उक्तम् इत्युक्तौ तैः इदानीं जात्युत्तरं दीयते जात्युत्तरम् इत्यस्य अर्थः छलेन दीयते उत्तरम् एवम् अर्थः साधारणतया वक्तव्यं छलेन दीयते जात्युत्तरत्वात् नेदं चोद्यमिति विकल्पपूर्वकं दोषम् आह इदं सर्वं जात्यादीना उच्यते तत् भवता इदानीं न लक्ष्ये नायाति अतः तद् मास्तु केवलं जात्युत्तरत्वात् इत्येव वक्तव्यं केवलं सिद्धान्ति एवञ्च एतत् वक्तव्यं चेत् तर्हि इदं सर्वं छलेन दीयते कुतः इत्युक्तौ विकल्पो निर्विकल्पस्य सविकल्पस्य वा भवेत् तर्हि तत्र एव वक्तव्यं भवद्भिः उच्यते किल सविकल्पस्य निर्विकल्पस्य लक्ष्यत्वं इत्यत्र भवता एव वक्तव्यं पश्यतु यो विकल्पः त्वया कृतः स निर्विकल्पो वा सविकल्पस्य वा भवेत् नाम त्वया यः विकल्पः कृतः अस्ति नाम तत् सविकल्पस्य कृतो वा निर्विकल्पस्य कृतो वा इति प्रथमतः वक्तव्यम् इदम् एतदस्ति एवं छलं कथं वर्तते तद् अत्यत्रैव द्रष्टव्यं तद् उक्तं
यो विकल्पः त्वया कृतः, त्वया नाम भवता इति अर्थः, त्वया कृतः वर्तते, सः किं निर्विकल्पस्य उत सविकल्पस्य, यदि सा विकल्पः अस्ति तर्हि तद् निर्विकल्पो वा सविकल्पो वा इति वक्तव्यम्। आद्ये प्रथमे पक्षे, यदि तत्र आद्ये नाम प्रथमे पक्षे नाम निर्विकल्पपक्षे इत्यर्थः। आद्ये इत्यत्र निर्विकल्प प्रथमदा अस्ति, अतः इत्युक्तम् आद्ये नाम निर्विकल्पस्य प्रथमे पक्षे यदि इदं सर्वं निर्विकल्पम् अस्ति इत्येव उच्यते चेत् तर्हि व्याहतिः स्यात्। तर्हि किम् उच्यते? व्याहति नाम वदतो व्याघातः भवति। वदतो व्याघातः इत्युक्तौ कः अर्थः? यतः अहं मौनी एव उक्तमस्ति, तत्र कुत्र साहित्यदर्पणे अस्ति इदम् एव एकम् उदाहरणम्। अहं मौनी नाम इदं सा अहं मौनी इति वक्ति। मौनी नाम कः अर्थः? हाँ मौन इत्यर्थः किल। तथापि सा किं वदति? वाचा वदति। तर्हि अहं मौनी इति कथं वक्तव्यं? तत्र चेत् पुनः पुनः वक्ति ब्रह्मचारी च मे पिता, मम पिता यद् वर्तते स ब्रह्मचारी अस्ति इति वक्तव्यं चेत् तर्हि कथं वक्तव्यं? मम पिता अपि वर्तते स ब्रह्मचारी अपि इति इदं वक्तव्यं चेत् कथं वक्तव्यं? नैव वक्तुं शक्यते वस्तुतस्तु। मम माता वन्द्या, मम माता नाम मम माता यद् वर्तते सा वन्द्या अस्ति। वन्द्या नाम यस्य एकमपि पुत्रं न जातं तदुच्यते वन्द्या इति। मम माता अस्ति किन्तु सा वन्द्या अस्ति, एवं वक्तुं शक्यते वा? पुत्रहीनस्तु पितामहः, एवञ्च एवमपि अस्ति पुनः तत्र किं पुत्रहीनस्तु पितामहः। मम पितामहः यद् वर्तते नाम अजोबा इति उच्यते किल पितामहः, स तु पुत्रहीनः, स पुत्र एव नास्ति तस्य, तथापि मम पुत्रः कथं वक्तुं शक्यते? इदं सर्वं स्वव्याघातः। स्वव्याघातः नाम एवं स्ववचन दुष्टत्वम् इत्यर्थः। स्वस्यैव वचने स्वस्यैव एतद् विरुद्धम् अर्थं वक्ति सः। सर्वम् अहं मौनी वक्तव्यं, तथा च वाचा वक्तव्यम्। अहं ब्रह्मचारी च मे पिता इति वक्तव्यम्। इदं सर्वं यद् वर्तते तत्सर्वं यदा मौनी यदा किम् एतद् स्वविरोधी वचन विरोधी यथा उच्यते तथा यथा विरोधी उच्यते स्ववचनं विरोधी वचनम् इत्यर्थः। तथैव अत्र निर्विकल्पं यदि उच्यते चेत् तस्य तर्हि निर्विकल्पम् इत्यत्र विकल्पः इत्यादिकं कुतः वक्तव्यं? विकल्पः एव न भवति। अतएव वक्तुम् एवं प्रथमे पक्षे व्याहतिः त्वयोक्तो व्याघातः नाम प्रथमे पक्षे त्वदमुक्तमेव वचनं त्वदैव विरोधी वचनमस्ति इत्यर्थः। अतः तद् नास्ति। एवञ्च व्याहतिः इति दोषः अस्ति। स्वस्यैव स्ववचनं न विस्मर्तव्यं। कः अर्थः इत्युक्तौ स्वस्य वचनं स्वतः न विस्मर्तव्यं किमपि। अतः वक्तुं तर्हि अत्र अन्यत्र नाम यदि सविकल्पः भवेत् तर्हि आत्माश्रयादयः, तत्र आत्माश्रयादयः इति उक्तमस्ति। अन्यत्र द्वितीयपक्षे अनवस्थादयः, तत्र प्रथमतः एतत् सर्वं वक्तव्यं किं तथा हि नाम अनवस्थादयः नाम तत्र आत्माश्रयदोषः अस्ति। तदनन्तरं किम् उक्तमस्ति यतोहि आत्माश्रयदोषः, अन्योन्याश्रयदोषः, चक्रिकादोषः, अनवस्थादोषः इति चतुर्थदोषाः सन्ति। तत्सर्वं केवलम् एतद् वक्तव्यं भवता बहु न वक्तव्यं। तत्र एतत् सर्वं बहु अध्ययनानन्तरमेव सर्वं लक्ष्य एतद् भवति, बुद्धो आरोहति, अन्यथा न आरोहति बुद्धो। आद्यवाद्यन्यत्र अनवस्थात्माश्रयादयः नाम आत्माश्रयदोषः अस्ति, तदनन्तरम् अन्योन्याश्रयदोषः अस्ति, तदनन्तरं चक्रिकादोषः अस्ति, अनवस्थादोषादयः एवमस्ति। तद् मास्तु, अन्यत् किमपि न उच्यते। तर्हि तस्य को अर्थः इत्युक्तौ एवञ्च इत्यनेन किं जातम् इत्युक्तौ
इदं गुण एवं एतदेव रूपेण इति उच्यते इदं गुण क्रिया जाति द्रव्य संबंध वस्तुषु समं तेन स्वरूपस्य सर्वम् एतद् इष्टिष्यताम् यतः न केवलम् अत्रैव इदं दूषणं नाम इदं दूषणं सविकल्पस्य वा निर्विकल्पस्य तत्रापि सविकल्पस्य विकल्पेन इत्यादिकं विकल्पेन सह वर्तते इति विकल्पः तर्हि विकल्पस्य इत्यनेन पुनः एकद्विकल्पम् इत्यादिकं सर्वमस्ति तत्र तत्सर्वम् अनवस्था इत्यादि दोषाः भवन्ति तत्र किमुच्यते इदं न अत्रैव दोषणम् अस्ति इति न किन्तु सर्वत्र एवं विधं पूर्वकं दूषणं प्रसरति एवं अस्माकं यद् विशेष अस्माकं यद् दोषाः यद् दीयते किल स च दोषाः सर्वत्र भवति नाम प्रमाण प्रमेय संशय प्रयोजन दृष्टान्त अवयव सिद्धान्त निर्णय वाद विकल्प झण्डा विदन्दा चाननम् इत्यादि स्थले अपि सर्वे दोषाः भवन्ति तत्सर्वं तत्र दत्तमस्ति नाम अत्युत्तराय मोडकटीकायां बहु उक्तमस्ति तत्सर्वं तत्तु इदानीं न वक्तव्यम् इति कृत्वा मया नोच्यते तर्हि किमुच्यते इदं विकल्पदूषणजातं गुणक्रियादिजातद्रव्यसम्बन्धवस्तुषु इदं विकल्पदूषणं यद् वर्तते तत्सर्वं न केवलम् अत्रैव इति नास्ति तर्हि कुत्र अस्ति गुणक्रियादिजात्यदिषु अपि वर्तते नाम गुणक्रियादिजात्यादि द्रव्य इत्यादि सर्वत्र वर्तते कुतः इत्युक्तौ गुणादिसम्बन्धेषु पञ्चसु समं नाम द्रव्य गुण कर्म सामान्य विशेष इत्यादि पंचान्तेषु गुणसम्बन्धेषु सर्वं सममेव अस्ति तथा पश्यतु गुणः निर्गुणे वर्तते वा अथवा गुणवती एवं वक्तव्यं गुणः यदि वर्तते चेत् तर्हि निर्गुणे भवति वा निर्गुणवती भवति अद्य पुनः किमुच्यते क्रियापि क्रियारहिते वर्तते वा क्रियायां वर्तते एतदपि वक्तव्यम् एवं रीत्या तत्र विकल्पः कर्तव्यः तर्हि पुनः तत्रैव पुनः एतदेव आद्य व्याघातः नाम निर्गुणं यदि गुणं रहितं चेत् तर्हि निर्गुणं भवेत् यदि तत्र निर्गुणे गुणः अस्ति चेत् तर्हि कथं वक्तव्यं तर्हि तत्र आदिदोषः पुनः आत्माश्रयः पुनः इत्यादि दोषः यदि निर्गुणं नास्ति किन्तु सगुणमेव अस्ति अतः सगुणे गुणः भवति इति उच्यते चेत् तर्हि पुनः आत्माश्रयः दोषादयः भवन्ति एवं रीत्या एतदुच्यते इति कृत्वा सर्वम् एतत् अन्यत्रापि मुह्यतमिति उक्तं ननु इदम् असदुत्तरं चेत् तत् किं सदुत्तरं तर्हि अत्र यत् सर्वम् उच्यते चेत् तर्हि कः अर्थः इत्युक्तौ एतत् सर्वं वस्तुतस्तु एतेन एकं मया उक्तं किल छलेन उक्तमस्ति इदं न सम्यक् उत्तरं न दत्तं छलेन उत्तरमस्ति तर्हि कीदृशं सम्यक् उत्तरमस्ति इति चेत् तद् उच्यते तेनैव नाम तेनैव विकल्पस्य असङ्गतत्वेन एतद् गुण्यादिकं सर्वं स्वरूपम् इष्यतां तस्य कः अर्थः इत्युक्तौ सर्वमपि वस्तुतस्तु गुण्यादिकं यद् वर्तते तत् सर्वम् इष्यतामेव नाम सर्वं स्वस्वरूपे एव वर्तन्ते इत्येव उच्यताम् एवं सर्वे गुणादयः एवं च गुणादयः इति उच्यते चेत् तर्हि सर्वे वस्तुस्वरूपे वर्तन्ते वस्तुस्वरूपे एव वर्तन्ते नाम सर्वेपि मिथ्याः सन्ति इत्यर्थः कः अर्थः इत्युक्तौ सर्वत् यदि पश्यामश्चेत् तर्हि अत्र कः अर्थः एक गुणक्रियादि द्रव्यमस्ति खलु इदं द्रव्यम् इदं गुणः इदं क्रिया एवं यद् वर्तते किल इदं सर्वं यद् वर्तते तत् सर्वं मिथ्या एव अस्ति इत्यर्थः वक्तव्यम् अतः एव तदुक्तं विकल्पे तदेव तत्र किमस्ति विकल्प तद्भावाभ्याम् असंसृष्टात्मवस्तूनि विकल्पितत्वलक्ष्यत्व संबंधाद्यास्तु कल्पिताः इत्येव वक्तव्यं विकल्प भवतु एव अन्यत्र प्रकृते किम् आयातं तद् भवतु अन्यत्र किमपि भवतु अस्माकं यद् इष्टमस्ति तत्र किमस्ति तद् उच्यता तत्र उच्यते विकल्पे इति विकल्प तद्भावाभ्यां नाम विकल्पेन विकल्पाभावेन च नाम विकल्पः तदनन्तरं तस्य अभावः नाम विकल्पस्य अभावः एतद् उभयेनापि असंसृष्टात्मवस्तूनि वस्तुतस्तु इदं विकल्पमपि नास्ति तदनन्तरं विकल्पमपि नास्ति अविकल्पमपि नास्ति तत्र अतः उक्तम् अतः एव असंस्पर्शे नाम आत्मवस्तु यद् वर्तते स तु न विकल्पोपि नास्ति एवं निर्विकल्पोपि नास्ति तदुक्तम् अतः एव संस्पर्शे रहते परमात्मवस्तूनि आत्मवस्तूनि नाम परमात्मवस्तूनि यदि रहते चेत् तर्हि किं वक्तव्यं विकल्पस्थितित्वलक्ष्यत्वसम्बन्धाद्याः इदं सर्वं वस्तुतस्तु किं कुत्र वर्तते सर्वेपि अत्र केवलम् एतद् वक्तव्यं किम् एतद् वस्तुतस्तु विकल्पो वा तदनन्तरं तस्य सविकल्पं तस्य अभावो वा इदं सर्वमपि वस्तुतस्तु तत्र आत्मनि नाम परमात्मनि न किमपि न किमपि तत्र सम्बन्धः एव नास्ति तथापि
अस्माभिः तु तत्र उच्यते किल, तत्र उक्तं सर्वे कल्पिताः, सर्वेपि पदार्थाः कल्पिताः एव वक्तव्यम्। नाम विकल्पितत्वं तदनन्तरं लक्ष्यत्वं संबंधादित्वं संबंधादित्वम् इदं सर्वमपि कल्पिताः एव वर्तते। नाम अत एव वक्तव्यं तादात्मिक आध्यात्मिकसंसर्गः इति उच्यते। तादात्म्यसंसर्गः यदुच्यते स च तादात्म्यसम्बन्धः स च अध्यासिकः एवमुच्यते। किम् अध्यासिकस्तादात्म्यसम्बन्धः इत्यत्र सर्वत्र उच्यते। अध्यासिक तादात्म्यसम्बन्धः कुतः इत्युक्तौ यत् किमपि भवति तत् सर्वं तत्र कल्पितत्वमेव अस्ति इति कृत्वा तद् वक्तव्यं वस्तुतस्तु तदेव उक्तं। प्रथमतः किम् उच्यते तत्र विकल्पितत्वं नाम किं, सविकल्पस्य निर्विकल्पस्य वयति पूर्वोक्तेन विषयीकृतत्वं तत्र उच्यते। नाम विकल्पितत्वं नाम सविकल्पस्य वा निर्विकल्पस्य वेति पूर्वोक्तेन विषयीकृतत्वम् इत्यर्थः। लक्ष्यत्वं लक्षणावृत्त्या ज्ञाप्यत्वं सम्बन्धः संयोगादि एवं सर्वम् अस्ति किल। तदुक्तम् आदिशब्देन द्रव्यादयो गृह्यते तु शब्दोदाहरणे तत्र द्रव्यं नाम गुणानाम् आश्रयः समवायिकारणं द्रव्यमिति वा तार्किके लक्षितं कर्मव्यतिरिक्तत्वे सति जातिमात्राश्रयो गुणः एवं नित्या एव वक्तव्यमस्ति। कुतः इत्युक्तौ प्रथमतः एवं वक्तव्यं यत्र सर्वं वस्तुतस्तु कल्पिताः इत्येव अर्थः। तत्र कथमस्ति तद् इदानीम् उच्यते। किं लक्ष्यत्वं नाम किं, लक्षणावृत्त्या ज्ञाप्यत्वं, सम्बन्धः नाम संयोगादि सम्बन्धः। तत्र प्रथमशब्देन किं वक्तव्यम् इत्युक्तौ द्रव्य आदिशब्देन किम् उच्यते इत्युक्तौ द्रव्यादयः गृह्यन्ते। प्रथमतः कथं वक्तव्यं, द्रव्यं नाम किं, गुणानाम् आश्रयो द्रव्यम् इत्येव वक्तव्यं। पुनः विकल्पः इति न कर्तव्यम्, अन्यथा सर्वं पूर्वतरवर्ति इत्येव भवति। अतः वक्तव्यं तत्रैव अस्ति गुणानां क्रियाद्रव्यत्वं नाम समवायिकारणत्वम् इत्येवं वक्तव्यम्। एवमेव कर्मव्यतिरिक्तत्वे सति जातिमात्राश्रयो गुणः, तर्हि गुणस्य किं लक्षणं कर्तव्यं चेत् तर्हि कर्मव्यतिरिक्तत्वे सति जातिमात्राश्रयो गुणः इति वक्तव्यं। नित्यमेक अनेकसुवृत्ति सामान्यमिति लक्षिता जातिः एवमेव संयोगवियोगयोः असमवायिकारणं जातीयं कर्म इति लक्षिता क्रिया। एते सर्वे स्वरूप वस्तुतस्तु इदं सर्वं यदस्ति तद् सर्वं कल्पितपदार्थत्वमेव अस्ति। इदं सर्वं कल्पितमस्ति। अतः एव अत्र कल्पिते वस्तुनि कल्पिते वस्तुनि वा कल्पितम् एकं पदार्थम् इदं अतः एव अत्र सर्वत्र वस्तुतस्तु इदं सर्वं किमस्ति इत्युक्तौ संसारः सम्पूर्णः माया प्रपञ्चो स च प्रपञ्चः किमस्ति स्वप्नवदर्थते। स्वप्नवते यत्किमपि अस्ति तत् सर्वं कल्पितमेव अस्ति किल। यत्किमपि भवतु तत्र सर्वं कल्पितमस्ति तथैव अत्रापि अस्ति। अतः तस्य सङ्कल्प विकल्पोऽपि तथैव कर्तव्यः इत्यर्थः। इत्थं वाक्यैस्तदर्थानुसन्धानं श्रवणं भवेत् युक्त्या सम्भावितात्वानुसन्धानं सिद्धत मननन्तु न तत् इत्थं युक्त्या सम्भावितत्वानुसन्धानं मननन्तु तत्। अतः एतावता ग्रन्थसन्दर्भे किमुक्तं तर्हि अस्य कर्म सम्पूर्णग्रन्थस्य को अर्थः इत्युक्तौ एवम् आकर्षयामः। इत्थं नाम यत् जगदुपादानम् इत्यादि द्वाग्रन्थवाक्योक्तजातप्रकारेण वाक्यैः तत्त्वमस्यादिवाक्यैश्च तदर्थानु अनुसन्धानं नाम तत्त्वमस्यादिवाक्यार्थः यद्वर्तते स च वाक्यार्थः सर्वदा यदा अनुसन्धानं भवति सर्वदा अनुसन्धानं क्रियते तदानीं तस्य जीवब्रह्मणो एकत्वलक्षणं भवति तदानीं तस्य अनुसन्धानं नाम श्रवणं भवेत्। श्रवणं नाम केवलम् एतद् न श्रवणं न एतद् न तत्र अनुसन्धानम् इत्यर्थः। श्रवणं नाम किम् अनुसन्धानं तस्य कीदृशः गुणः इत्युक्तौ तत्त्वमस्यादिवाक्यार्थस्य यद् ब्रह्मणा यद् वर्तते नाम यद् ब्रह्म तस्यैव अखण्डं ब्रह्म इति यदस्ति तदेव ब्रह्मस्य सर्वदा अनुसन्धानं यदा भवति तदानीं भवति एतत् किं श्रवणं। युक्त्या एवञ्च यदि शब्दस्पर्शादयो वेद्या इत्यादिना अस्माभिः उक्तमस्ति किल तस्यैव यदा युक्तिः उच्यते तदानीं भवति मननं तदेव उक्तं। युक्त्या संभावित एकता इत्यन्तेन ग्रन्थसन्दर्भेण उक्तप्रकारेण संभावितत्वानुसन्धानं श्रुतस्य अर्थस्य उपपद्यनत्वं यदस्ति तत्तु मननं नाम मननम् इत्यर्थः एवम् उक्तमस्ति। ताभ्यां निर्विचिकित्से अर्थे चेतसः स्थापितस्य यत् एकतानत्वमेतद्धि निदिध्यासनम् उच्यते। एवञ्च एतत् श्रवणं मननं निदिध्यासनम् एवम् इदं सर्वम् अन्तरङ्गसाधनमस्ति।
तत्र प्रथमतः उक्तं श्रवणं श्रवणं तु मया उक्तं किल वस्तुतः तु बहु उक्तमस्ति उपक्रमोपसंहारादि इत्यादिना तत् सर्वस्य एकमेव अर्थः कियत् यद् किं मया उक्तम् उपक्रमोपसंहारादि अनुसन्धानेन यद्भवति तद्भवति श्रवणं तदनन्तरं यत् तत्र यदि व्यक्ति काचित् एतद् भवति किं कोऽपि दोषः भवति कोऽपि एवमस्ति संशयः भवति तर्हि तस्य संशयस्य सम्यक्तया मननम् एवं कर्तव्यं तस्य सर्वस्य निरासनं कर्तव्यं तद्भवति मननम् इदानीम् उच्यते ताभ्यां निर्विचिकित्से अर्थे चेतस स्थापितस्य तु एवं ताभ्यां श्रवणमननाभ्यां नाम श्रवणेन मननेन च यदा निर्विचिकित्सा अर्थः नाम निर्गता विचिकित्सा संशयः नाम सर्वं संशयं सम्पूर्णरहितं जातमस्ति यत्किमपि संशयो नास्ति तदानीं यदा तद् यदुच्यते तदानीं निर्विगतस्मिन् अर्थे तस्मिन् विषये नाम तस्मिन् अर्थे स्थापितस्य अस्माकं मनसः यत् पूर्वं सम्पूर्णतया तस्य अनुसन्धानं तद् मन एतद् निधिध्यासनं तदुक्तं निर्विचिकित्से अर्थे नाम यथैव उक्तं देशबन्धस्य चित्तस्य धारणा एवं यत्र उक्तमस्ति कुत्र देशबन्धस्य धारणा इति योगसूत्रे उक्तमस्ति योगसूत्रे उक्तमस्ति तदेव उक्तम् इति पतञ्जलिना उक्तत्वात् एकतानत्वं नाम सर्वदा एकाकारवृत्तिः एकमेव वक्तव्यं ब्रह्म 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 इत्येव वक्तव्यम् अन्यत् किमपि नास्ति तच्च अस्माकं तत्रैव वक्तव्यं नाम इदं वक्तव्यं नाम इति वस्तुतस्तु तन्न अपेक्षते इदं वक्तव्यमिति न इत्यस्य अर्थः तादृश सम्पूर्णतया निर्विचिकित्से अर्थे नाम सम्पूर्णतया संशयरहिते अर्थे नाम विषये यदा अस्माकं चेतसः सम्यक् स्थापनं भवति नाम तत्रैव अस्माकं गतिः भवति अन्यत् किमपि नास्ति तदानीं तत् मननं भवति तत् श्रवणं निधिध्यासनं भवति निधिध्यासनं भवति एकादेवक्तुम् एकाकारवृत्तिप्रवाहवत्वं केवलम् एक एव आकारः भवति तत्र कः ब्रह्म इत्येव आकारः अन्यत् किमपि नास्ति तदानीं भवति एतत् क्रियाध्यासनम् उच्यते तत्र योगशास्त्रे अस्ति तत्र प्रत्येकतानता ध्यानं यदा ध्यानं भवति तस्य निधिध्यासनम् इत्यर्थः ध्यानमित्यस्य को अर्थः यदा एकतानता भवति प्रत्ययस्य एकदैव भवति तदानीं भवति तद् ध्यानं तदर्थं किती झाले